ॐ नमो नारायणाय। दशकं 52 ब्रह्मगर्वशमनम्। अन्यावतारनिकरेष्वनिरीक्षितं ते भूमातिरेकमभिवीक्ष्य तदागमोक्षे ब्रह्मा परीक्षितुमना सपरोक्षभावं निन्येत वत्सकगणान् प्रवितत्य मायां वत्सानवीक्ष्य विवशे पशुपोत्करे तान् आनेतु काम इव दातृमतानुवर्ती त्वं सामि भुक्तकबलो गतवान् तदानीं भुक्तान् स्थिरोदितव सरोज भवः कुमारान् वत्सायितस्तदनु गोपगणायितस्त्वं शिक्यादिभाण्ड मुरलीगवलादिरूपः प्राग्वद्विहृत्य विपिनेषु चिराय सायं त्वं माययाथ बहुधा व्रजमाययाथ त्वामेव शिक्य गवलादिमयं ददानः भूयस्त्वमेव पशुवत्सकबालरूपः गोरूपिणी विरपि गोपवधूमयीभिः आसादितोऽसि जननी विरतिप्रहर्षात् जीवं हि कञ्चिदभिमानवशात् स्वकीयं मत्वा तनूज इति रागभरं वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनुं प्रीतिं ययुर्न कियतीं वनिताश्च गावः एवं प्रतिक्षण विजृम्भितहर्षभारनिःशेषगोप गणलालितभूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ नवपुरातनवत्सपालान् दृष्ट्वा विवेकमसृणेः द्रुहिणे विमूढे प्रादीदृश प्रतिनवान् मकुटाङ्गदादि भूषांश्चतुर्भुज युजः सजलाम्बुदाभान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगि व्यासेवितान् कमलभूर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमां निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य दाता मायानिमग्नहृदयो विमुमोह यावद् एको बभूवित तदा कबलार्धपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वाहं नत्वा च नूतवति दातरिं धामयाते पोतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयाधिपविभोः परिपाहि रोगात् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।